स्वस्ति पूषा सूरो दधातु न स्वस्ति द्यावा पृथिवी सुखेतुना स्वस्ते वायुमुपब्रवामहै सोमो स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये आदित्यासो भवन्तु नः विश्वे देवानो अद्य स्वस्तये वैश्वानरो वसुरग्निस्वस्तये देवावन्तभव स्वस्तये स्वस्ति नो रुद्रः भासः स्वस्ति मित्रवरुणा स्वस्ति पार्थेवजे स्वस्ति न इन्द्राश्चाकिष्ट स्वस्ति नो मदिते पृथ्वी स्वस्ति पन्थामनुचरेम सूर्याचन्द्रमसा विव पुनर्ददता ज्ञाता जानता सङ्गमेमहि कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ सहस्राशीर्षा पुरुषा सहस्राक्ष सहस्रपात् सौम्यं विश्वतो ऋत्वाद्यष्टदशाङ्गुलम् पुरुष एवेदं सर्वय सूरय च भव्यम् उदाम्रतत्त्वशेषान्वयनेनातिरोहते एतावाहनस्य महिमा तोजाय अष्टपुरुषः पादोस्य विश्वाः भूतानि त्रिपादस्यामृतं दिवे यत्पुरुषेण हविषा देवा यज्ञमदन्मता वदन्तो अस्यासेदाज्यं ग्रीष्मैर्वशरद्भिः यज्ञं हरिषि प्रोक्षं पुरुषं जातमकृतः येन देवाः यजन्तः साध्यार्षाय श्रये तस्मात् यज्ञः सर्वभूतसम्भृतं वृषधान्यं पशूनाञ्चाग्रे वायव्याः नारण्यान् ग्राम्याश्रये तस्मात् यज्ञः सर्वभूतवृक्षसामानि यज्ञिरे छन्दांसि यज्ञिरे तस्मात् तस्मादश्वाः जायन्त एके च भयातः तावो यज्ञिरे तस्मात् जाताः जावयाः यत्पुरुषं यथा दुःखनिधा व्याकल्पयन् मुखं किमस्य गौभावो पूर्ववादः उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृतः पूर्वतदस्य यद्वैश्यापद्यां श्रोत्रो अजायत चन्द्रमा मनसो जातश्चक्षो सूर्यो अजायत मुखादिन्द्राश्चाग्निश्च प्राणाद्वायुराजायत नाभ्यासीदन्तरिक्षं श्रेष्ठाद्यौ समावर्तत पद्भ्यां भूमिर्निशश्रोता तथा लोकामकल्पयन् सप्तास्याः सन्परिधयस्त्रिसप्तसमिधा कृताः देवायद्यन्तं वानाबद्धं पुरुषं पशुं यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाको महिमानः सचन्त यत्र पूर्वे साध्या सन्ति देवाः अतो देवावन्तु नो यतो विष्णुर्विचक्रमे पृथिव्यां सप्तधामाभिः इदं विष्णुर्विचक्रमे त्रेधा निदादे पदं समूढमस्य पांसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः अतो धर्माणि धारयन् विष्णु कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रासयज्ञसखाः तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयाः दिवि एव चक्षुरादातम् अद्विष्टाः सोऽविपन्यवो जागृहान् स्वस्तमिन्दते विष्णो यत्परमं पदम् अयन्ते अस्तु हरिः सोमारेभिः सुतः
जुषाण इन्द्र हरिभिर्नः गह्यादिष्टहरे संरथम् अस्य वामस्य बलितस्य वो दुस्तस्य भ्राता मध्यमो हस्त्यष्णाः तृतीयो भ्राता घृतपृष्ठो हस्यात्राः पश्य विश्वदेव सप्तपुत्रम् स्वाधिष्ठया मदिष्ठया पवस्व सोमधाराय इन्द्राय पातवे सुतः सोमा पुनानो हर्षति सहस्राधारोऽद्यावे वायोरिन्द्राजनिष्कृतम् प्रणयेन्दो महेतना ऊर्मिन्न बिभ्रादर्शसि अभिदेवा मया स्याः हिन्वन्ति सूरमुस्रायस्वसारो जामयस्पतिः महामिन्दो महीयुवाः पावमानं पारं ब्रह्म ये पठन्ति मनीषिणः सप्त जन्म भवेत् विप्रोधनाढ्यो वेदपरागः दशोऽन्तराण्ड्रोचांशैव पावमानि शतानि षट् एतज्जुह्वञ्जपे मन्त्रो घोरमृत्युभयं भवेत् आनो भद्राकृता वयन्त विश्वतो दग्धा सोऽपरिता स उद्भिदाः देवानो यथा सदमिद्व्रते असन्नप्रायो रक्षितारो दिवे दिवे हंसशोषि सद्वसुरन्तरिक्षसद्गोता वेदिशततीर्तिर्तरोण्णशत वृषद्वरसद्रोतसव्योमसदब्जा गोजारुतुजा द्विजाव्रतम् हरि ओम् भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पाशेमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवांस्तनोभिर्व्याशेम देवैर्यदायोः नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं प्रथमं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं त्वत्तशिष्ठते सर्वं जगदिदं त्वयि लयमेष्यते सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुरशिवं तारेण रुद्धम् एतत्तमस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगोहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः
एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारुणमच्युतम् आविर्भूतं च षष्ठ्यादौ प्रकृते पुरुषास्वरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो प्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने श्रीकृष्णाय श्रीवरदमूर्तये नमः। माध्वेर्णा सन्तोषादेः मधुनक्ता मुदोषसो मधुमत्वा देवव्रजाः मधुद्यौरस्तु न पिता मधुमानो वनस्पतिर्मधुमापो सूर्याः माध्वीर्गावो भवन्तु नः स्वादुक्वावस्पतिव्याय जन्माने स्वादुरेन्द्राय स्वावेदनं मे स्वादुर्मित्राय वरुणाय वायवे बृहस्पताय मदो मामदाभ्यः स्वादोरापक्षिमया ससमेधा स्वाद्यो वरिभो वित्तारस्य विश्वेयं देवौतमर्त्या सोमतो ब्रुवन्तो विसञ्चरन्ति चन्द्रमा मनसो जातश्चक्षो सूर्यो जायत मुखादिन्द्राश्चाग्निश्च प्राणाद् वायुराजायत जनितायो विधाता धामानि वेदभुवनानि विश्वा यो देवानां नामधा एकदं संकृष्णं भुवनायन्त्यन्या विश्वतः चक्षुरथ विश्वतो मुखो विश्वतो पावृत विश्वतः संबाहुभ्यां नमति सम्पदत्तेज्या भूमि जनयन् देवैकाः राजाधिराजाय प्रसय साहिने नमो वयं वै शरणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय
मोदिरादोत्तमार्पवति सर्वस्याभ्ये सर्वस्य चित्ते सर्वमेव तेनाप्नोति सर्वं जयते स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्टं राज्यं महाराजमाधिपत्यमयं समन्तपर्याये स्यात् सार्वभौमः सर्वैशान्तादा परार्थात् पृथिव्यै समुद्रपर्यन्ताया ये क्राणिते तदप्येष श्लोको विहितो मृतप्रवेष्टारमृतस्यावसङ्ग्रहे आवेदस्य नाम प्रेरिष्वे देवा सभासदेते सांसृष्टन्दनमुभयोः समाकृतमस्मभ्योः दत्ता वरुणस्य मह्यः प्रियं ददा नारदाय शत्रापराजिता स्वपनिलायन्ताम् ॐ निशसेदगणपते गणेशत्वामा पूर्वे प्रथमं कवीनाम् नरते तत्क्रियते किञ्चनारे महामर्कं वागवं चित्रमार्चा स्वस्ति मन्त्रार्था सत्या सन्तो चतुस्सारपर्यन्तं वो ब्राह्मणेभ्यः शुभं भवतु राजा धार्मिको भवतु सर्वे जनाः सुखिनो भवन्तु विश्वात्मक श्री महागणपतये नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि हरिणीं सुवर्णारजतस्राजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावाह तामावाह जातवेदो लक्ष्मीमनापगामिनीं यस्यां हिरण्यं विन्देयं कामश्रं पुरुषानहम् अश्वपूर्वामृतमध्यामस्तिनाथ प्रबोधिनीं श्रियो देवीमुपावये श्रीर्मा देवीर्जोषताम् कांसोऽस्मितामिरण्यप्राकारां मार्तां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिवोपावये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्ति श्रियो लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्णेन शतां तां प्रणोमि आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नोदन्तो मायान्तरायाश्च भाया लक्ष्मीः उपैतु मां देव सखा कीर्तिश्रमणेन सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुद्धिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबोधिमसमृद्धिं च सर्वाणिर्णुतमे गृहात् गन्धद्वारान्दुरादर्शा नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपावये श्रियम् मनसखा ममाकोद्यं वाच सत्यमाश्रीमहे पशूनां रूपमन्नस्य मयि श्रीशयतां यशाः कर्दमेन प्रजा भूता मयि सन्तव कर्दमा श्रियो भासयामे कुले मातरौ पद्ममालिनीम् आपसृजन्तु सिघ्नानि चिक्लितावसमे गृहे निचा देवी मातरं श्रियो भासयामे कुले आर्तां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावाह आर्तां व्यक्करिणीं यष्टिं सुवर्णां मे ममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावाह वैनादेय सोमो पिबत व्रत्रः सोमो धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो न
लक्ष्मी प्रियसखीं देवीं नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्कमश्रीदाशिक्रीतविश्रोतः ऋषय श्रियपुत्रांश्च श्रीदेवी देवता चन्द्राभां श्रियमीशाना सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसङ्काशं श्रियं लक्ष्मीमुपास्महे रक्षोणा विश्वदर्शनिरभियो निमयो हतं दृढा सवस्तमासा तथा परिवोदातामभ्यष्टवृत्रहन्तामः पर्षिरातो भगवानाम् अभ्यर्षमहानां देवान् वेदिमन्दसा अभिवाचमुतश्रवाः वामच्चाचरामसि तदिदर्तो दिवे दिवे हिन्दोत्वेन आशसाः गुणातीते परिश्रुतं सोमं सूर्यस्य दुहिता वारेण शश्वतातना तमीमण्वे समर्या गृह्णन्ति योषाणोदश वसारपारे दिवे तमे हिण्वन्त्य गृहोदमन्ति वागुरन्त्रतिं त्रिधातु वारणं वधो भीममज्ञ सोममिन्द्राय पतवे अस्येदिन्द्रो मदेश्वा विश्वा वृत्राणि जिघ्नते शूरो मगा च मौहते पवस्वदेव वीरते पवित्रो संहरं ह्यः इन्दमिन्दो वृषाविषा